नारायणाखिलगुरो भगवन्नमस्ते। सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द। तदनुनन्दममन्दशुभास्पदं नृपपुरीकरदानकृते गतं समवलोक्य जगादभवत्पिता विदितकंससहायजनोद्यमः। अयि सखे तव बालकजन्ममा सुखयतेऽद्य निजात्मजजन्मवत् इति भवत्पितृताम्रजनायके समधिरोप्य शशंसतमादरात्। इह च सन्त्यनिमित्तशतानि ते कटकसीम्नि ततो लघुगम्यता इति च तद्वचसा व्रजनायको भवदपायभियादृतमाययौ। अवसरे खलु तत्र च काचन व्रजपदे मधुराकृतिरङ्गना तरलषट्पदलालितकुन्तला कपटपोतकते निकटं गता। सपदि साहृतबालकचेतना निशिचरान्वयजा किल पूतना। व्रजवधूष्विह केयमिति क्षणं विमृशति शुभवन्तमुपाददे। ललितभावविलासहृतात्मभिः युवतिभिः प्रतिरोधुमपारिता। स्तनमसौ भवनान्तनिषेदुषी प्रददुषी भवते कपटात्मने। समधिरुह्य तदङ्कमशङ्कितः त्वमत बालकलोपनरोषितः। महदिवाम्रफलं कुचमण्डलं प्रतिचुचूषितदुर्विषदूषितम्। असुभिरेव समं धयति त्वयि स्तनमसौ स्तनितोपमनिस्वना। निरपतद्भयदायिनि जंवपुः प्रतिगता प्रविसार्य भुजावुभौ। भयदघोषणभीषणविग्रह श्रवणदर्शनमोहितवल्लवे। व्रजपदे तदुरस्थलखेलनं ननुभवन्तमगृह्णत गोपिकाः। भुवनमङ्गलनामभिरेव ते युवतिभिर्बहुधा कृतरक्षणः। त्वमयिवातनिकेतननाथ माम् अगदयन् कुरु तावकसेवकम्। नारायणाखिलगुरो भगवन्नमस्ते। सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द। व्रजेश्वरः शौरिवचो निशम्य समाव्रजन्नध्वनिभीतचेताः। निष्पिष्टनिःशेषतरुं निरीक्ष्य कञ्चित्पदार्थं शरणं गतस्त्वां। निशम्य गोपी वचनादुदन्तं सर्वेऽपि गोपा भयविस्मयान्धाः। त्वत्पातितं घोरपिशाचदेहं देहुर्विदूरेऽथ कुठारकृत्तं। त्वत्पीतपूतस्तनतच्चरीरात् समुच्चलन्नुच्चतरो हि धूमः। शङ्कामधादाकरवः किमेषः किं चादनो गौर्गुलवोऽथ वेति। मदङ्गसङ्गस्य फलं न दूरे क्षणेन तावद्भवतामपि स्यात्। इत्युल्लपन्वल्लवतल्लजेभ्यः त्वं पूतना मातुनुथा सुगन्धिं। चित्रं पिशाच्या नहतः कुमारः चित्रं पुरैवा कतिशौरिणेदम् इति प्रशंसन् किल गोपलोको भवन्मुखालोकरसे न्यमाक्षीत्। दिने दिनेऽथ प्रतिवृद्धलक्ष्मीरक्षीणमाङ्गल्यशतो व्रजोऽयं। भवन्निवासादैवासुदेव प्रमोदसान्द्रः परितो विरेजे। गृहेषु ते कोमलरूपहास मिथः कथा सङ्कुलिता कमन्यः।
वृत्तेषु कृत्येषु भवन्निरीक्ष्य समागतः प्रत्यहमत्यनन्दन् अहो कुमारो मयि दत्तदृष्टिः स्मितं कृतं मां प्रतिवत्सकेन ये हि मामित्युपसार्य पाणि त्वयैष किं न कृतं वधूभिः भवद्वपुस्पर्शन कौतुकेन करात्करं गोपवधूजनेन नीतस्त्वमाताम्रसरोजमाला व्यालं विलोलं वतुलामलासीः निपाययन्ति स्तनमङ्कगं त्वां विलोकयन्ति वदनं हसन्ति दशां यशोदा कतमां न भेजे सतादृशः पाहि हरे गदान्माम्। नारायणाखिल गुरो भगवन्नमस्ते। सर्वत्र गोविन्दनाम संकीर्तनं गोविन्दा गोविन्दा। कदापि जन्मर्क्षदिने तव प्रभो निमन्त्रितज्ञातिवधूमहीसुराः महानसस्त्वां सविधे निधाय सा महानसाध्वौ ववृते व्रजेश्वरी ततो भवत्राणनियुक्तबालका प्रभीतिसङ्क्रन्दनसङ्कुलारवैः विमिश्रमश्राविभवत्समीपतः परिस्फुटद्दारुचटच्चटारवः ततस्तदा कर्णनसम्भ्रमश्रम प्रकम्पिवक्षोजभरा व्रजाङ्गनाः भवन्तमन्तर्ददृशुः समन्ततः विनिष्पतद्दारुणदारुमध्यगम् शिशोरहो किमभूदिति द्रुतं प्रधाव्यनन्दः पशुपाश्च भूसुराः भवन्तमालोक्य यशोदया धृतं समाश्वसन्नश्रुजलार्द्रलोचनाः कस्कोऽनुकौतस्कुत एष विस्मयो विसङ्कटं यच्छकटं विपाटितं न कारणं किञ्चिदिहेति ते स्थिताः स्वनासिका दत्तकरास्त्वदीक्षकाः कुमारकस्यास्य पयोधरार्थिनः प्ररोधने लोलपदाम्बुजाहतं मया दृष्टमनो विपर्यगात् इतीशते पालकबालका जगुः भिया तदा किञ्चिदजानतामिदं कुमारकाणामतिदुर्घटं वचः भवत्प्रभावाभिदुरैरितीरितं मनागिवाशङ्क्यत दृष्टपूतनैः प्रवाळताम्रं किमिदं पदं क्षतं सरोजरम्यौनुकरौ विरोजितौ इति प्रसत्पत्करुणातरङ्गिताः त्वदङ्गमापस्पृशुरङ्गनाजनाः अये सुतं देहि जगत्पते कृपा तरङ्गपातात् परिपातमध्यमे इति स्म सङ्गृह्य पिता त्वदङ्गकं मुहुर्मुहुर्श्लिष्यति जातकण्टकः अनोनिलीनः किल हन्तुमागतः सुरारिरेवं भवता विहिंसितः रजोऽपि नो दृष्टममुष्य तत्कथं सशुद्धसत्त्वे त्वयि लीनवान् ध्रुवं प्रपूजितैस्तत्र ततो द्विजातिभिः विशेषतो लम्भितमङ्गलाशिषः व्रजं निजैर्बाल्यरसैर्विमोहयन् मरुत्पुराधीशरुजां जहीहि मे। नारायणाखिल गुरो भगवन्नमस्ते। सर्वत्र गोविन्दनाम संकीर्तनं गोविन्दा गोविन्दा। त्वामेकदा गुरुमरुत्पुरनाथ वोढुं गाढाधिरूढगरिमाणमपारयन्ति माता निधाय शयने किमिदं भतेति ध्यायन्त्यचेष्टत गृहेषु विनिष्टशङ्का तावद्विदूरमुपकर्णितघोरघोष व्याजृम्भिपांसु पटली परिपूरिताशः वात्या वपुः स किल दैत्यवरस्तृणावर्
ताख्यो जहार जनमानसहारिणं त्वाम् उद्धामपां सुतिमिरा हतदृष्टिपाते द्रष्टुं किमप्यकुशले पशुपाललोके हा बालकस्य किमिति त्वदुपान्तमाप्ता माता भवन्तमविलोक्य भृशं रुरोद तावत् स दानववरोऽपि च दीनमूर्तिः भावत्कभारपरिधारणलूनवेगः सङ्कोचमापतदनुक्षतपां सुघोषे घोषे व्यतायत भवज्जननी निनादः रोदोपकर्णनवशादुपगम्य गेहं क्रन्दत्सु नन्दमुखगोपकुलेषु दीनः त्वां दानवस्त्वकिल मुक्तिकरं मुमुक्षुः त्वय्यप्रमुञ्चति पपात वियत्प्रदेशात् रोधाकुलास्तदनु गोपगणा बहिष्ट पाषाणपृष्ठभुवि देहमतिस्थविष्टम् प्रैक्षन्त हन्त निपतन्तममुक्ष्य वक्ष्यसि अक्षीणमेव च भवन्तमलं हसन्तम् ग्रावप्रपातपरिपिष्टगरिष्ठदेह भ्रष्टासुदुष्टदनुजोपरिधृष्टहासम् आघ्नानमम्बुजकरेण भवन्तमेत्य गोपादधोर्गिरिवराधिवनीलरत्नम् एकैकमाशु परिगृह्य निकामनन्दन् नन्दादिगोपपरिरब्धविचुम्बिताङ्गम् आदातु कामपरिशङ्कितगोपनारी हस्ताम्बुजप्रपतितं प्रणुमो भवन्तम् भूयोऽपि किन्नु कृणुमप्रणतार्तिहारी गोविन्द एव परिपालयतात् सुतं नः इत्यादि मातरपितृप्रमुखैस्तदानीं सम्प्रार्थितस्त्वदवनाय विभो त्वमेव वातात्मकं दनुजमेव मयि प्रधून्वन् वातोद्भवान् मम गदान् किमुनो धुनोषि किं वा करोमि पुनरप्यनिलालयेश निःशेषरोगशमनं मुहुरर्थये त्वाम् नारायणाखिलगुरो भगवन्नमस्ते सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द गूढं वसुदेवगिरा कर्तुं ते निष्क्रियस्य संस्कारान् हृद्गतहोरातत्वो गर्गमुनिः त्वद्गृहं विभो गतवान् नन्दोऽथ नन्दितात्मा वृन्दिष्ठं मानयन्नमुं यमिनां मन्दस्मिदार्द्रमूचे त्वत्संस्कारान् विधातुमुत्सुकधीः यदुवंशाचार्यत्वात् सुनिभृतमिदक्मार्यकार्यमिति कथयन् गर्गो निर्गतपुलकः चक्रे तव साग्रजस्य नामानि कथमस्य नाम कुर्वे सहस्रनाम्नो ह्यनन्तनाम्नो वा इति नूनं गर्गमुनिः चक्रे तव नाम नामरहसि विभो कृषिधातुणकाराभ्यां सत्तानन्दात्मतां किलाभिलपत् जगदघकर्षित्वं वा कथय दृशिः कृष्णनाम ते व्यतनोत् अन्यांश्च नामभेदान् व्याकुर्वन्नग्रजे च रामादीन् अतिमानुषानुभावं न्यगदत्वामप्रकाशयन् पित्रे स्निह्यति यस्तव पुत्रे मुह्यति स न मायिकैः पुनः शोकैः द्रुह्यति यः स तु नश्येत् इत्यवदत्ते महत्त्वमृषिवर्यः जेष्यति बहुतरदैत्यान् नेष्यति निजबन्धुलोकममलपदं श्रोष्यति सुविमलकीर्तिरस्येति भवद्विभूतं ऋषिरुचे अमुनैव सर्वदुर्गं तरितास्तकृतास्थमत्र तिष्ठध्वं हरिरेवेत्यनभिलपन् इत्यादि त्वामवर्णयत् स मुनिः गर्गेऽथ निर्गतेऽस्मिन्
नन्दितनन्दादिनन्द्यमानस्त्वं मद्गदमुद्गतकरुणो निर्गमय श्रीमरुत्पुराधीश। नारायणाखिलगुरो भगवन्नमस्ते। सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द। अयि सबलमुरारे पाणिजानुप्रचारैः किमपि भवनभागान् भूषयन्तौ भवन्तौ चलितचरणकञ्जौ मञ्जुमञ्जीरशिञ्जा श्रवणकुतुकभाजौ चेरतुश्चारुवेगात् मृदु मृदु विहसन्तौ उन्मिषद्दन्तवन्तौ वदनपतितकेशौ दृश्यपादाब्जदेशौ भुजगलितकरान्त व्यालगत्कङ्कणाङ्कौ मतिमहरतमुच्चै पश्यतां विश्वनृणाम् अनुसरति जनौघे कौतुकव्याकुलाक्षे किमपि कृतनिनादं व्याहसन्तौ द्रवन्तौ वलितवदनपद्मं पृष्ठतो दत्तदृष्टि किमिव न विदधाते कौतुकं वासुदेव। द्रुतगतिषु पतन्तौ उत्थितौ लिप्तपङ्कौ दिवि मुनिभिरपङ्कै सस्मितं वन्द्यमानौ धृतमथ जननीभ्यां सानुकम्पं गृहीतौ मुहुरपि परिरब्धौ द्राग्युवां चुम्बितौ च स्नुतकुचभरमङ्के धारयन्ती भवन्तं तरलमति यशोदा स्तन्यदा धन्यधन्या कपटपशुपमध्ये मुग्धहासाङ्कुरन्ते दशनमुकुलहृद्यं वीक्ष्य वक्त्रं जहर्ष। तदनु चरणचारी दारकै साकमारात् निलयततिषु खेलन् बालचापल्यशाली भवनशुकविलालान् वत्सकांश्चानुधावन् कथमपि कृतहासैर्गोपकैर्वारितो भूः। हलधरसहितस्त्वं यत्र यत्रोपयातः विवशपतितनेत्रा तत्र तत्रैव गोप्यः विगलितगृहकृत्या विस्मृतापत्यभृत्याः मुरहरमुहुरत्यन्ताकुला नित्यमासन् प्रतिनवनवनीतं गोपिका दत्तमिच्छन् कलपदमुपगायन् कोमलं क्वापि नृत्यन् सदय युवतिलोकैर्अर्पितं सर्पिरश्नन् क्वचन नवविपक्वं दुग्धमप्यापिबस्त्वं। मम खलु बलिगेहे याचनं जातमास्ताम् इह पुनरबलानाम् अग्रतो नैव कुर्वे इति विहितमति किं देवसन्त्यञ्जयाञ्चां दधिघृतमहरस्त्वं चारुणाचूरणेन तव दधिघृतमोषे घोषयोषा जनानाम् अभजद हृदि रोषो नावकाशं न शोकः हृदयमपि मुषित्वा हर्षसिन्धौ न्यधास्त्वं समम शमय रोगान् वातगेहाधिनाथ। शाखाग्रेथ विधुं विलोक्य फलमित्यम्बां च तातं मुहुः सम्प्रार्थ्यात तदा तदीयवचसा प्रोक्षिप्तबाहौ त्वयि चित्रं देवशशी सते करमगात् किं ब्रूमहे सम्पतः ज्योतिर्मण्डलपूरिताखिलवपुः प्रागाविराड्रूपताम् किं किं पतेदमिति सम्भ्रमभाजमेनं ब्रह्मार्णवेक्षणममुं परिमज्यतातं मायां पुनस्तनयमोहमहीवितन्वन् आनन्दचिन्मय जगन्मय पाहि रोगात्। नारायणाखिलगुरो भगवन्नमस्ते।
सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द अयि देवपुरा किल त्वयि स्वयमुत्थानशये स्तनन्धये परिजृम्भणतो व्यपावृते वदने विश्वमचष्टवल्लवी पुनरप्यथ बालकैः समं त्वयि लीलानिरते जगत्पते फलसञ्चय वञ्चनक्रुधा तव मृद्भोजनमूचुरर्भकाः अयि ते प्रलयावधौ विभो क्षितितो यादि समस्तभक्षिणः मृदुपाशनतो रुजा भवेत् इति भीता जननी चुकोपसा अयि दुर्विनयात्मकत्वया किमु मृत्सा भतवत्स भक्षिता इति मातृगिरं चिरं विभो वितथां त्वं प्रतिजग्निषे हसन् अयि ते सकलैर्विनिश्चिते विमतिश्चेद्वदनं विदार्यता इति मातृविभर्सितो मुखं विकसत्पद्मनिभं व्यधारयः अपि मृल्लवदर्शनोत्सुकां जननीं तां बहुतर्पयन्निव पृथिवीं निखिलां न केवलं भुवनान्यप्यखिलान्यदीदृशः कुहचिद्वनमम्बुधे क्वचित् क्वचिदभ्रं कुहचिद्रसातलं मनुजादनुजा क्वचित् सुराः ददृशे किं न तथा त्वदानने कलशाम्बुधिशायिनं पुनः परवैकुण्ठपदाधिवासिनं स्वपुरश्च निजार्भकात्मकं कतिधा त्वां न ददर्श सा मुखे विकसद्भुवने मुखोदरे ननु भूयोऽपि तथा विधाननः अनया स्फुटमीक्षितो भवान् अनवस्थां जगतां बतातनोत् धृततत्त्वधियं तदाक्षणं जननीं तां प्रणयेन मोहयन् स्तनमम्बदिशेत्युपासजन् भगवन्नद्भुतबाल पाहि माम्। नारायणाखिलगुरो भगवन्नमस्ते। सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द। एकदा दधिविमाथकारिणी मातरं समुपसेदिवान् भवान् स्तन्यलोलुपतया निवारयन् अङ्कमेत्यपपिवान् पयोधरौ अर्धपीतकुचकुड्मले त्वयि स्निग्धहासमधुराननाभुजे दुग्धमीशदहने परिसृतं धर्तुमाशु जननी जगामते सामिपीतरसभङ्गसङ्गत क्रोधभारपरिभूतचेतसा मन्थदण्डमुपगुह्य पाटितं हन्तदेवदधिभाजनं त्वया उच्छलध्वनितमुच्चकैस्तदा सन्निशम्य जननी समादृता त्वद्यशो विसरबद्धदर्शसा सद्य एव दधिविसृतं क्षितौ वेदमार्गपरिमार्गितं वृषा त्वामवीक्ष्य परिमार्गयन्त्यसौ सन्ददर्श सुकृतुन्युलूखले दीयमाननवनीतमोतवे त्वां प्रगृह्य बत भीतिभावना भासुरानन सरोजमाशु सा रोषरोषितमुखी सखी पुरो बन्धनाय रशनामुपाददे बन्धुमिच्छति यमेव सज्जन स्तम्भवन्तमयि बन्धुमिच्छति सा नियुज्य रशनागुणान् बहून् द्व्यङ्गुलो नमखिलं किलैक्षत विस्मितोऽस्मितसखी जनेक्षितां स्विन्नसन्नवपुषं निरीक्ष्यत नित्यमुक्तवपुरप्यहो हरे बन्धमेव कृपयान्वमन्यथाः स्थीयतां चिरमुलूखले खलेति
आगता भवनमेव सा यदा प्रागुलूखलबिलान्तरे तदा सर्पिरर्पितमदन्नवास्थिताः यद्यपाशसुगमो विभो भवान् संयुतः किमु सपाशयानया एवमादिदिविजैरभिष्टुतो वातनाथ परिपाहि मां गदात्। नारायणाखिलगुरो भगवन्नमस्ते। सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द। मुदासुरौघैस्त्वमुदारसम्मदैः उदीर्य दामोदर इत्यभिष्टुतः मृदूदरस्वैरमुलूखले लगन् अदूरतो द्वौ ककुभा उदैक्षथाः कुबेरसूनुर्नलकूबराभिदः परो मणिग्रीव इति प्रथां गतः महेशसेवाधिगतः श्रियोन्मदौ चिरं किल त्वद्विमुखावखेलता सुरापगायां किल तौ मदोत्कटौ सुरापगायद्बहुयौवतावृतौ विवाससौ केलिपरौ स नारदः भवत्पदैकप्रणवो निरैक्षत भिया प्रियालोकमुपातवाससं पुरो निरीक्ष्यापि मदान्धचेतसौ इमौ भवद्भक्त्युपशान्तिसिद्धये मुनिर्जगौ शान्तिमृते कुतः सुखम् युवामवाप्तौ ककुभात्मतां चिरं हरिं निरीक्ष्याथ पदं स्वमाप्नुतम् इति ऋतौ तौ भवदीक्षणस्पृहा गतौ व्रजान्ते ककुभौ बभूवतुः अतन्दमिन्द्रद्रुयुगं तथाविधं समेयुषामन्थरगामिना त्वया तिरायितूलू खलु रोधनिर्धुतौ चिराय जीर्णौ परिपातितौ तरु अभाजिशाखिद्वितयं यदा त्वया तदैव तद्गर्भतला निरेयुषा महात्विषा यक्षयुगेन तत्क्षणात् अभाजि गोविन्द भवानपि स्तवैः इहान्यभक्तोऽपि समेष्यति क्रमात् भवन्तमेतौ खलु रुद्रसेवकौ मुनिप्रसादाद् भवदङ्घ्रिमागतौ गतो वृणानौ खलु भक्तिमुत्तमा ततस्तरुदारुणदारुणारभ प्रकम्पि सम्पाति निगोपमण्डले विलज्जितत्वज्जननी मुखे क्षिणा व्यमोक्षिनन्देन भवान् विमोक्षदः महीरुहोर्मध्यगतो भतार्भको हरेः प्रभावादपरीक्षतोऽधुना इति ब्रुवाणैर्गमितो गृहं भवान् मरुत्पुराधीश्वर पाहि मां गदात्। नारायणाखिलगुरो भगवन्नमस्ते। सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द। भवत्प्रभावा विदुरा हि गोपाः तरुप्रपातादिकमत्र गोष्ठे अहेतुमुत्पातगणं विशङ्क्य प्रयातुमन्यत्र मनोवितेनुः तत्रोपनन्दाभिदगोपवर्यः जगौ भवत्प्रेरणयैव नूनम् इतः प्रतीच्यां विपिनं मनोज्ञं वृन्दावनं नाम विराजतीति बृहद्वनं तत्खलु नन्दमुख्याः विधाय गौष्ठीनमथ क्षणेन त्वदन्वितत्वज्जननी निविष्ट गरिष्ठया नानुगता विचेलुः अनो मनोज्ञध्वनिधेनुपाले खुरप्रणादान्तरतो वधूभिः भवद्विनोदालपिताक्षराणि प्रपीयनाज्ञायतमार्गधैर्यं निरीक्ष्य वृन्दावनमीशनन्दत् प्रसूनकुन्दप्रमुखद्रुमौघम् अमोदताशाद्वलसान्द्रलक्ष्म्या हरिन्मणिकुट्टिमपुष्टशोभम् नवाकनिर्व्यूढनिवासभेदेषु
अशेषगोपेषु सुखासितेषु वनश्रियं गोपकिशोरपाले विमिश्रितपर्यगलोकथास्त्वाम् अरालमार्गागतनिर्मलापां मरालकूजाकृतनर्मलापां निरन्तरस्मेरसरोजवक्त्रां कलिन्दकन्यां समलोकयस्त्वं मयूरकेकाशतलोभनीयं मयूखमालाशबलं मणीनां विरिञ्चलोकस्पृशमुच्चशृङ्गैः गिरिं च गोवर्धनमैक्षथास्त्वं समं ततो गोपकुमारकैस्त्वं समं ततो यत्र वनान्तमागाः ततस्ततस्तां कुटिलामपश्यः कलिन्दजां रागवतीमिवैकां तथा विधेऽस्मिन् विपिने पशव्ये समुत्सुको वत्सगणप्रचारे चरन् सरामोऽथ कुमारकैस्त्वं समीरगेहाधिपपाहि रोगात्। नारायणाखिलगुरो भगवन्नमस्ते। सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द। तरलमधुकृद्वृन्दे वृन्दावनेथ मनोहरे पशुपशिशुभिः साकं वत्सानुपालनलोलुपः हलधरसखो देव श्रीमन्विचेरितधारयन् गवलमुरळीवेत्रं नेत्राभिरामतनुद्युतिः विहितजगतीरक्षं लक्ष्मीकराम्बुजलालितं ददति चरणद्वन्द्वं वृन्दावने त्वयि पावने किमिव न बभौ सम्पत् सम्पूरितं तरुवल्लरी सलिलधरणी गोत्र क्षेत्रादिकं कमलापते विलसदुलपेकान्ता रान्ते समीरणशीतले विपुलयमुनातीरे गोवर्धनाचलमूर्धसु ललितमुरलीनाद सञ्चारयन् खलु वात्सकं क्वचन दिवसे दैत्यं वत्साकृतिं त्वमुदैक्षथाः रभसविलसत्पुच्छं विच्छायतोऽस्य विलोकयन् किमपि वलितस्कन्धं रन्ध्रप्रतीक्षमुदीक्षितं तमत चरणे बिभ्रामयन् मुहुरुच्चकैः कुहचन महावृक्षे चिक्षेपितक्षतजीवितं निपतति महादैत्ये जात्या दुरात्मनि तत्क्षणं निपतनजवक्षुण्ण शोणीरुहक्षतकानने दिवि परिमिळद्वृन्दाः वृन्दारका कुसुमोत्करैः शिरसि भवतो हर्षात् वर्षन्ति नाम तदा हरे सुरभिलतमामूर्धन् यूर्ध्वं कुतः कुसुमावळी निपतति तवेत्युक्तः बालैः सहेलमुदैरयः झटिति धनुजक्षेपे नोर्ध्वं गतस्तरुमण्डलात् कुसुमनिकरः सोऽयं नूनं समेति शनैरिति क्वचन दिवसे भूयो भूयस्तरे परुषातपे तपनतनया पाथः पातुं गता भवदादयः चलितगरुतं प्रेक्षा मासुर्भकं खलु विस्मृतं क्षितिधरगरुच्छेदे कैलासशैलमिवापरम् पिबति सलिलं गोप व्राते भवन्तमभिद्रुतः स किल निगिलन्नग्नि प्रख्यं पुनर्द्रुतमुद्वमन् दलयितुमगात्रोट्या कोट्या तदाशु भवान् विभो खलजनभिदा चुञ्चुः चञ्चू प्रगृह्य ददारतं सपदि सहजां सन्दृष्टुं वामृतां खलु पूतनाम् अनुजमघमप्यग्रे गत्वा प्रतीक्षितुमेव वा शमननिलयं याते तस्मिन् बके सुमनो गणे किरति सुमनो वृन्दं
वृन्दावनागृहमय्यथाः ललितमुरलीनादं दूरानिशम्य वधूजनैः त्वरितमुपगम्यारात् आरूढमोदमुदीक्षितः जनितजननीनन्दा नन्दः समीरणमन्दिर प्रतितवसते शौरे दूरीकुरुष्व ममामयान्। नारायणाखिलगुरो भगवन्नमस्ते। सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द। कदाचन व्रजशिशुभिः समं भवान् वनाशने विहितमतिः प्रगेतराम् समावृतो बहुतरवत्समण्डलैः सते मनैर्निरगमदीशजे मनैः विनिर्यतस्तव चरणाम्बुजद्वयात् उदञ्चितं त्रिभुवनपावनं व्रजः महर्षयः पुलकधरैकलेबरैः उदूहिरे धृतभवदीक्षणोत्सवाः प्रचारयत्य विरलः शाद्वलेतले पशून् विभो भवति समं कुमारकैः अघासुरो निरुणदघाय वर्तनी भयानकः सपदि शयानकाकृतिः महाचलप्रतिमतनोर्गुहानिभ प्रसारितप्रथितमुखस्य कानने मुखोदरं विहरणकौतुकाद्गताः कुमारका किमपि विदूरगे त्वयि प्रमादतः प्रविशति पन्नगोदरं क्वथत्तनौ पशुपकुले सवात्सके विदन्निदं त्वमपि विवेशितः प्रभो सुहृज्जनं विशरणमाशु रक्षितुं गलोदरे विपुलितवर्ष्मणा त्वया महोरगे लुठति विरुद्धमारुते द्रुतं भवान् विदलितकण्ठमण्डलो विमोचयन् पशुपशून् विनिर्ययौ क्षणं दिवि त्वदुपममात्ममास्थितं महासुरप्रभव महो महो महते विनिर्गते त्वयुतु निलीनमञ्जसा नभस्थले नृतुरथो जगुःसुराः सविस्मये कमलभवादिभिः सुरैः अनुद्रुतस्तदनुगतः कुमारकैः दिने पुनस्तरुणदशामुपेयुषि स्वकैर्भवानतनुत भोजनोत्सवं विषाणिकामपि मुरलीं नितम्भके निवेशयन् कबलधरः कराम्बुजे प्रहासयन् कलवचनै कुमारकान् बुभोजिथ त्रिदशगणैर्मुदा नुतः सुखाशनं त्विह तव गोपमण्डले मखाशनात् प्रियमिव देवमण्डले इति स्त्रुतस्त्रिदशवरैर्जगत्पते मरुत्पुरी निलयगदात् प्रपाहि माम् बिभ्रद्वेणुं जठरपटयोः शृङ्गवेत्रे च कक्षे वामे पाणौ मसृणकवलं तत्फलान्यङ्गुलीषु तिष्ठन्मध्ये स्वपरिसुहृदो हासयन्नर्मभिः स्वैः स्वर्गे लोके मिषति बुभुजे यज्ञभोग्बालकेलिः नारायणाखिलगुरो भगवन्नमस्ते सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द हरिः ओं श्रीगुरुभ्यो नमः हरिः ओं गीताध्यानम् ॐ पार्थाय प्रतिबोधितां भगवता नारायणेन स्वयं व्यासेन ग्रथितां पुराणमुनिना मध्ये महाभारतम् अद्वैतामृतवर्षिणीं भगवतीम् अष्टादशाध्यायिनीम् अम्ब त्वामनुसन्दधामि भगवद्गीते भवद्वेषिणीम् नमोऽस्तु ते व्यासविशालबुद्धे पुल्लारविन्दायतपत्रनेत्र येन त्वया भारततैलपूर्णः
प्रज्वालितो ज्ञानमयप्रदीपः प्रपन्नपारिजाताय तोत्रवेत्रैकपाणये ज्ञानमुद्राय कृष्णाय गीतामृतदुहे नमः। सर्वोपनिषदो गावो दोग्धा गोपालनन्दनः पार्थो वत्ससुधीर्भोक्ता दुग्धं गीतामृतं महत्। वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुम्। भीष्मद्रोणतटा जयद्रथजला गान्धारनीलोत्पला शल्यग्राहवती कृपेण वहनी कर्णेन वेलाकुला अश्वत्थामविकर्णघोरमकरा दुर्योधनावर्तिनी सोत्तीर्णा खलु पाण्डवैरणनदी कैवर्तकः केशवः। पाराशर्यवचः सरोजममलं गीतार्थगन्धोत्कटं नानाख्यानककेसरं हरिकथा सम्बोधनाबोधितं लोके सज्जनषट्पदैरहरः पेपीयमानं मुदा भूयद्भारतपङ्कजं कलिमल प्रध्वंसिन श्रेयसे। मूकं करोति वाचालं पङ्गुं लङ्घयते गिरं यत्कृपातमहं वन्दे परमानन्दमाधवम्। यं ब्रह्मा वरुणेन्द्ररुद्रमरुतः स्तुन्वन्ति दिव्यैस्तवैः वेदैः साङ्गपदक्रमोपनिषदैर्गायन्ति यं सामगाः। ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यं योगिनो यस्यान्तं न विदुः सुरासुरगणाः। देवाय तस्मै नमः देवाय तस्मै नमः देवाय तस्मै नमः। ॐ श्रीपरमात्मने नमः। अथ पञ्चदशोऽध्यायः पुरुषोत्तमयोगः। श्रीभगवानुवाच ऊर्ध्वमूलमधः शाखम् अश्वत्थं प्राहुरव्ययं छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित्। अधश्चोर्ध्वं प्रसृतास्तस्य शाखाः गुणप्रवृद्धा विषयप्रबालाः। अधश्च मूलान्यनुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके। न रूपमस्येह तथोपलभ्यते नान्तो न चादिर्न च सम्प्रतिष्ठा। अश्वत्थमेनं सुविरूढमूलम् असङ्गशस्त्रेण दृढेन छित्त्वा ततः पदं तत्परिमार्गितव्यं यस्मिन् गता न निवर्तन्ति भूयः। तमेव चाद्यं पुरुषं प्रपद्ये यतः प्रवृत्तिः प्रसृता पुराणी। निर्मानमोहाजितसङ्गदोषाः अध्यात्मनित्या विनिवृत्तकामाः। द्वन्द्वैर्विमुक्ता सुखदुःखसङ्घैः गच्छन्त्यमूढा पदमव्ययं तत्। न तद्भासयते सूर्यः न शशाङ्को न पावकः यद्गत्वा न निवर्तन्ते तद्धाम परमं मम। ममैवांशो जीवलोके जीवभूतः सनातनः। मनःषष्ठानीन्द्रियाणि प्रकृतिस्थानि कर्षति। शरीरं यदवाप्नोति यच्चाप्युत्क्रामतीश्वरः गृहे त्वैतानि संयाति
वायुर्गन्धानि वाशयात् श्रोत्रं चक्षुस्पर्शनं च रसनं घ्राणमेव च अधिष्ठाय मनश्चायं विषयानुपसेवते उत्क्रामन्तं स्थितं वापि भुञ्जानं वा गुणान्वितं विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषः यतन्तो योगिनश्चैनं पश्यन्त्यात्मन्यवस्थितं यतन्तोऽप्यकृतात्मानः नैनं पश्यन्त्यचेतसः यदादित्यगतं तेजः जगद्भासयतेऽखिलं यच्चन्द्रमसि यच्चाग्नौ तत्तेजो विद्धि मामकं गामाविश्य च भूतानि धारयाम्यहमोजसा पुष्णामि चौषधी सर्वाः सोमो भूत्वा रसात्मकः अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणापानसमायुक्तः पचाम्यन्नं चतुर्विधं सर्वस्य चाहं हृदि सन्निविष्टः मत्तस्मृतिर्ज्ञानमपोहनं च वेदैश्च सर्वैरहमेव वेद्यः वेदान्तकृद्वेदविदेव चाहम् द्वाविमौ पुरुषौ लोके क्षरक्षाश्चर एव च क्षरः सर्वाणि भूतानि कूटस्थोऽक्षर उच्यते उत्तमः पुरुषस्त्वन्यः परमात्मेत्युदाहृतः यो लोकत्रयमाविश्य बिभर्त्यव्यय ईश्वरः यस्माक्षरमतीतोऽहम् अक्षरादपि चोत्तमः अतोऽस्मि लोके वेदे च प्रतितः पुरुषोत्तमः यो मामेवमसम्मूढः जानाति पुरुषोत्तमं स सर्वविद् भजति मां सर्वभावेन भारत इति गुह्यतमं शास्त्रम् इदमुक्तं मया नघ एतद्बुद्ध्वा बुद्धिमान् स्यात् कृतकृत्यश्च भारत ॐ तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे पुरुषोत्तमयोगो नाम पञ्चदशोऽध्यायः। हरिः ओम् श्रीगुरुभ्यो नमः। हरिः ओम्। नारायणाखिलगुरो भगवन्नमस्ते। सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द। अन्यावतारनिकरेष्वनिरीक्षितं ते भूमातिरेकमभिवीक्ष्य तदाघमोक्षे ब्रह्मा परीक्षितुमनस परोक्षभावं निन्येथ वत्सकगणान् प्रवितत्य माया वत्सानवीक्ष विवशे पशुपोत्करेतान् आनेतु काम इव धातृमतानुवर्ती त्वं सामि भुक्तकबलो गतवांस्तदानीं भुक्तां स्थिरोधितसरोजभवः कुमारान् वत्सायितस्तदनुगोपगणायितस्त्वं शिक्यादिभाण्डमुरळीगवलादिरूपः प्राग्वद्विहृत्य विपिनेषु चिराय सायं त्वं माययाथ बहुधा व्रजमाययाथ त्वामेव शिक्यगवलादिमयं दधानः भूयस्त्वमेव पशुवत्सकबालरूपः गोरूपिणीभिरपि गोपवधूमयीभिः
आसादितोऽसि जननीभिरतिप्रहर्षात् जीवं हि कञ्चिदभिमानवशात् स्वकीयं मत्वा तनूज इति रागभरं वहन्त्यः आत्मानमेव तु भवन्तमवाप्य सूनुं प्रीतिं ययुर्न कियतीं वनिताश्च गावः एवं प्रतिक्षणविजृम्भितहर्षभार निःशेषगोपगणलालितभूरिमूर्तिं त्वामग्रजोऽपि बुबुधे किल वत्सरान्ते ब्रह्मात्मनोरपि महान् युवयोर्विशेषः वर्षावधौ नवपुरातनवत्सपालान् दृष्ट्वा विवेकमसृणे द्रुहिणे विमूढे प्रादेदृशप्रतिनवान् मकुटाङ्गदादि भूषाश्चतुर्भुजयुजः सजलाम्बुदाभान् प्रत्येकमेव कमलापरिलालिताङ्गान् भोगीन्द्रभोगशयनान् नयनाभिरामान् लीलानिमीलितदृशः सनकादियोगी व्यासेवितान् कमलभूर्भवतो ददर्श नारायणाकृतिमसङ्ख्यतमां निरीक्ष्य सर्वत्र सेवकमपि स्वमवेक्ष्य धाता मायानिमग्नहृदयो विमुमोह यावद् एको बभूविथ तदा कबलार्धपाणिः नश्यन्मदे तदनु विश्वपतिं मुहुस्त्वां नत्वा च नूतवति धातरिधामया ते पोतैः समं प्रमुदितैः प्रविशन्निकेतं वातालयाधिपविभो परिपाहि रोगात्। नारायणाखिलगुरो भगवन्नमस्ते। सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द। अतीत्य बाल्यं जगतां पते त्वम् उपेत्य पौगण्डवयो मनोज्ञम् उपेक्ष्य वत्सवनमुत्सवेन प्रावर्तथा गो गणपालनाय उपक्रमस्यानुगुणैव सेयं मरुत्पुराधीश तव प्रवृत्तिः गोत्रापरित्राणकृतेऽवतीर्णः तदेव देवारपथास्तदा यत् कदापि रामेण समं वनान्ते वनश्रियं वीक्ष्य चरन् सुखेन श्रीधामनाम्नः स्वसखस्य वाचा मोदादगाधेनुककाननं त्वम् उत्तालताली निवहे त्वदुक्त्या बलेन धूतेऽथ बलेन दोर्भ्यां मृदुःखरश्चाभ्यपतत्पुरस्तात् फलोत्करोधेनुकदानवोऽपि समुद्यतो धैनुकपालनेऽहं कथं वधं धैनुकमद्य कुर्वे इतीव मत्वा ध्रुवमग्रजेन सुरौघयोद्धारमजीघनस्त्वं तदीयभृत्यानपि जम्बुकत्वे नोपागता नग्रजसंयुतस्त्वं जम्बूफलानीव तदा निरास्तः तालेषु खेलन् भगवन् निरास्तः विनिघ्नति त्वय्यथ जम्बुकौघं सनामकत्वाद्वरुणस्तदानीं भयाकुलो जम्बुकनामधेयं श्रुतिप्रसिद्धं व्यधितेति मन्ये तवावतारस्य फलं मुरारे सञ्जातमद्येति सुरैर्नुतस्त्वं सत्यं फलं जातमिहेतिहासे बालैः समं तालफलान्यभुङ्क्ताः मधुद्रवसृन्ति बृहन्ति तानि फलानि मेदो भरभृन्ति भुक्त्वा तृप्तैश्च दृप्तैर्भवनं फलौघं वहद्भिरागा खलु बालकैस्त्वं हतो हतो धेनुक इत्युपेत्य फलान्यदद्भिर्मधुराणि लोकैः जयेति जीवेति नुतो विभो त्वं मरुत्पुराधीश्वर पाहि रोगात्। नारायणाखिलगुरो भगवन्नमस्ते। सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द। त्वत्सेवोत्कत्सौभरिर्नाम पूर्वं
काळिन्द्यन्तर्द्वादशाब्दं तपस्यन् मीनव्राते स्नेहवान् भोगलोले तार्क्ष्यं साक्षात् ऐक्षताग्रे कदाचित् त्वद्वाहं तं सक्षुधं त्रिक्षसूनुं मीनं कञ्चिज्जक्षतं लक्षयन् सः तप्तश्चित्ते शप्तवानत्र चेत्त्वं जन्तून् भोक्ता जीवितं चापि मोक्ता तस्मिन् काले कालीयक्ष्वेलदर्पात् सर्पाराते कल्पितं भागमश्नन् तेन क्रोधात् त्वत्पदाम्भोजभाजा पक्षक्षिप्तत्तद्दुरापं पयोगात् घोरे तस्मिन् सूरजा नीरवासे तीरे वृक्षा वीक्षता क्ष्वेलवेगात् पक्षिव्राता पेतुरभ्रे पतन्तः कारुण्यार्द्रं त्वन्मनस्तेन जातं काले तस्मिन्नेकदा सीरपाणिं मुक्त्वा याते यामुनं काननान्तं त्वय्युद्धामग्रीष्मभीष्मोष्मतप्ताः गोपाला व्यापिबन् क्ष्वेलतोऽयं नश्यज्जीवान् विच्युतान् क्ष्मातलेतान् विश्वान् पश्यन् अच्युतं त्वं दयार्द्रः प्राप्योपान्तं जीवयामासि तद्राक् पीयूषाम्भोर्वर्षिभिः श्रीकटाक्षैः किं किं जातो हर्षवर्षातिरेकः सर्वाङ्गेष्वेत्युत्थिता गोपसङ्घाः दृष्ट्वाग्रे त्वां त्वत्कृतं तद्विदन्तं तौमालिङ्गन् दृष्टनानाप्रभावाः गावश्चैवं लब्धजीवाक्षणेन स्फीतानन्दात् त्वां च दृष्ट्वा पुरस्तात् द्रागावव्रुः सर्वतो हर्षबाष्पं व्यामुञ्चन्त्यो मन्दमुद्यन्निनादाः रोमाञ्चोऽयं सर्वतो नः शरीरे भूयस्यन्तः काचिदानन्दमूर्छा आश्चर्योऽयं क्ष्वेलवेगो मुकुन्देति उक्तो गोपैनन्दितो वन्दितो भूः एवं भक्तान् मुक्तजीवानपि त्वं मुग्धापाङ्गै अस्तरोगां स्तनोषि तादृग्भूतस्फीतकारुण्यभूमा रोगात्पाया वायुगेहाधिनाथ नारायणाखिलगुरो भगवन्नमस्ते सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द अथवारिणि घोरतरं फणिनं प्रतिवारयितुं कृतधीर्भगवन् धृतमारिततीरगनीपतरुं विषमारुतशोषितपर्णचयम् अधिरुह्य पदाम्बुरुहेण च तं नवपल्लवतुल्यमनोज्ञरुचा हृदवारिणि दूरतरं न्यपत परिघूर्णितघोरतरङ्गगणे भुवनत्रयभारभृतो भवतो गुरुभारविकम्पि विजृम्भिजल परिमज्जयति स्म धनुष्शतकं तटिनी झटिति स्फुटघोषवती अथ दिक्षु विदिक्षु परीक्षुभितभ्रमितोदरवारिनिनादभरैः उदकादुदगादुरगाधिपते त्वदुपान्तमशान्तरुषान्धमनाः फणशृङ्गसहस्रविनिस्मृमर ज्वलदग्निकणोग्रविशाम्बुधरम् पुरतः पणिनं समलोकयथा बहुशृङ्गिणमञ्जनशैलमिव ज्वलदक्षिपरीक्षरदुग्रविश श्वसनोष्मभरः स महाभुजग परिदश्य भवन्तमनन्तबलं परिवेष्टयदस्फुटचेष्टमहो अविलोक्य भवन्तमथाकुलिते तटगामिनि बालकधेनुगणे व्रजगेहतलेऽप्यनिमित्तशतं समुदीक्ष्य गता यमुनां पशुपाः
अखिलेषु विभो भवदीयदशाम् अवलोक्य जिहासुषु जीवभरम् फणिबन्धनमाशु विमुच्य जवा उदगम्यतः सजुषा भवता अधिरुह्य ततः फणिराजफणा ननृते भवता मृदुपादरुचा कलशिञ्जितनूपुरमञ्जुमिळत् करकङ्कणसङ्कुलसङ्क्वणितम् जहृषुः पशुपास्तु तुषुर्मुनयो ववृषुः कुसुमानि सुरेन्द्रगणाः त्वयि नृत्यति मारुतगेहपते परिपाहि स मां त्वमदान्तगदात् त्वयि नृत्यति मारुतगेहपते परिपाहि स मां त्वमदान्तगदात् त्वयि नृत्यति मारुतगेहपते त्वयि पाहि स मां त्वमदान्तगदात् रुचिरकम्पितकुण्डलमण्डल सुचिरमीशननर्तितपन्नगे अमरताडितदुन्दुभिसुन्दरं वियति गायति दैवतयौवते नमति यद्यदमुष्य शिरोहरे परिविहाय तदुन्नतमुन्नतं परिमथन् पदपङ्करुहाचिरं व्यहरथा करतालमनोहरं त्वदवभग्नविभुग्नफणागणे गलितशोणितशोणितपाथसि फणिपताववसीदति सन्नताः तदबलास्तव माधवपादयोः अयि पुरैव चिराय परिश्रुत त्वदनुभावविलीनहृदोहिताः मुनिभिरप्यनवाप्यपथैस्तवैः नुनुपुरीश भवन्तमयन्त्रितं फणिवधूगणभक्तिविलोकन प्रविकसत्करुणाकुलचेतसा फणिपतिर्भवताच्युतजीवितस्त्वयि समर्पितमूर्तिरवानमत् रमणकं व्रजवारिधिमध्यगं फणिरिपूर्णकरोति विरोधिता इति भवद्वननान्यति मानयन् फणिपतिर्निरगादुरगैः समं फणिवधूजनदत्तमणिव्रज ज्वलितहारदुकूलविभूषितः तटगतैः प्रमदाशु विमिश्रितैः समगता स्वजनैर्दिवसावधौ निशि पुनस्तमसा व्रजमन्दिरं व्रजितुमक्षमयेव जनोत्करे स्वपति तत्र भवच्चरणाश्रये तव कृशानुररुन्धसमन्ततः प्रभुदितानथ पालय पालयेति उदयतार्तरवान् पशुपालकान् अवितुमाशुपपाथ महानलं किमिह चित्रमयं खलु ते मुखं शिखिनिवर्णत एव हि पीतता परिलसत्यधुना क्रिययाप्यसौ इति नुतः पशुपैर्मुदितैर्विभो हर हरे दुरितैः सह मे गदान् नारायणाखिल गुरो भगवन्नमस्ते।